स्वरसन्धिः अ प्लस अ इक्वल टू आ, अथ प्लस अयम इक्वल टू अथायम। सूत्रम अकसवर्णे दीर्घः। अस्य अपवाद चतुष्टयम्। प्रथमं शक प्लस अन्धुः इक्वल टू शकन्धुः। अत्र वार्तिकं वर्तते शकन्ध्वादिषु पररूपं वाच्यम्। द्वितीय अपवादः पच प्लस अ प्लस अन्ति इक्वल टू पचन्ति अतो गुणे इति सूत्रम्। तृतीय अपवादः राम प्लस अम रामम्। सूत्रम् अमि पूर्वः। चतुर्थ अपवादः अ प्लस अपेहि अ अपेहि। सूत्रम् निपात एकाञ्जनाम् इति प्रगृह्य संज्ञा। सूत्रम् प्लुत प्रगृह्य अचिनित्यम् इति प्रकृतिभावः। द्वितीयम् अ प्लस आ इक्वल टू आ, अत्र प्लस आस्ते इक्वल टू अत्रास्ते। सूत्रम् अकसवर्णे दीर्घः। तृतीयः अ प्लस ई इक्वल टू ए, मम प्लस इच्छा ममेच्छा। सूत्रम् आद्गुणः। चतुर्थः अ प्लस ई इक्वल टू ए, तव प्लस ईप्सितम् इक्वल टू तवेप्सितम्। अत्रापि आद्गुणः। अस्य अपवादः स्व प्लस ईरः इक्वल टू स्वैरः। अत्र वार्तिकं वर्तते स्वादिरेरिणोः इति वृद्धिः। पंचमम् अ प्लस उ इक्वल टू ओ, तस्य प्लस उन्नतिः इक्वल टू तस्योन्नतिः। अत्रापि आद्गुणः। षष्ठ अ प्लस उ इक्वल टू ओ, वृक्षस्य प्लस ऊर्ध्वम् इक्वल टू वृक्षस्योर्ध्वम्। आद्गुणः। अस्य अपवादः प्र प्लस ऊढः प्रौढः। अत्र प्रादुहोढोढ्यैष्यैष्येषु। अ प्लस ऋ इक्वल टू अर्, सप्त प्लस ऋषयः इक्वल टू सप्त ऋषयः। आद्गुणः। अस्य अपवादः सप्त ऋषयः। अत्र ऋत्यकः इति सूत्रेण पाक्षिकः प्रकृतिभावः। द्वितीय अपवादः उप प्लस ऋच्छति उपार्चति। सूत्रम् उपसर्गाद्रति धातौ। अष्टमः अ प्लस ऋ इक्वल टू अर्, तत्र प्लस ऋणाति तत्र ऋणाति। अत्रापि आद्गुणः। नवमम् अ प्लस ल अल्, तव प्लस लकारः तवल्कारः। अत्रापि आद्गुणः। दशमः अ प्लस ए ऐ, अत्र प्लस एव अत्रैव। सूत्रम् वृद्धिरेचि। अस्य अपवादः प्र प्लस एजते प्रेजते। सूत्रम् एङि पररूपम्। द्वितीय अपवादः अव प्लस आ प्लस इहि एहि अवेहि। सूत्रम् ओमाङोश्च। एकादश अ प्लस ऐ इन्द्रस्य प्लस ऐरावतः इन्द्रस्य ऐरावतः। अत्रापि वृद्धिर् एचि। द्वादश अ प्लस ओ औ, क्षीर प्लस ओदनः क्षीरौदनः। अत्रापि वृद्धिरेचि। अस्य अपवादः बिम्ब प्लस ओष्टम् बिम्बोष्टम् बिम्बौष्टम्। वोत्वोष्ठयोः समासेवा इति वार्तिकम्। द्वितीय अपवादः शिवाय प्लस ओम शिवायोम्। अत्रापि वृद्धिरेचेः अपवादः ओमाङोश्च। त्रयोदशः अ प्लस औ मधुर प्लस औषधम् मधुरौषधम्। अत्रापि वृद्धिरेचि। चतुर्दश आ प्लस अ आ, तथा प्लस अस्तु तथास्तु। अकसवर्णे दीर्घः। अस्य अपवादः आ प्लस अत्र वर्तसे। अत्रापि निपात एकाञ्जनाम् इति प्रगृह्य संज्ञा प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति
भावः। 15 आ प्लस आ इक्वल टू आ। सीता प्लस आसीत् सीतासीत् अकसवर्णे दीर्घः। 16 आ प्लस इ ए रमा प्लस इति रमेति अत्र आद्गुणः। अनन्तरं 17 आ प्लस इ ए सा प्लस ईश्वरी सेश्वरी आद्गुणः। 18 आ प्लस उ ओ येषा प्लस उन्नता येषोन्नता आद्गुणः। 19 आ प्लस उ ओ सा प्लस ऊर्मिः सोर्मिः आद्गुणः। 20 आ प्लस ऋ अर् राजा प्लस ऋषिः राजर्षिः आद्गुणः। अस्य अपवादः राज ऋषिः। अत्रापि ऋत्यकः इति पाक्षिकः प्रकृतिभावः। 21 आ प्लस ल अल् मया प्लस लकारः मयल्कारः अत्र आद्गुणः। 22 आ प्लस ए ऐ तथा प्लस एव तथैव अत्र वृद्धिरेचि। 23 आ प्लस ऐ त्वया प्लस ऐरेयम् त्वयैरेयम् अत्रापि वृद्धिरेचि। 24 आ प्लस ओ औ येषा प्लस ओदनम् येषोदनम् अत्रापि वृद्धिरेचि। 25 आ प्लस औ तया प्लस औत्सुक्यम् तयौत्सुक्यम् वृद्धिरेचि। 26 ई प्लस अ इक्वल टू य इति प्लस अत्र इत्यत्र इको यनचि। 27 ई प्लस आ या उपरि प्लस आस्ते उपर्यास्ते अत्रापि इको यनचि। ई प्लस ई पचति प्लस इव पचतीव अत्रापि अकसवर्णे दीर्घः। अस्य अपवादः ई प्लस इन्द्रः ई इन्द्रः अत्रापि निपात एकाञ्जना इति प्रगृह्य संज्ञा प्लुत प्रगृह्याचिनित्यम् इति प्रकृतिभावः। 29 ई प्लस ई अधि प्लस ईश्वरः अधीश्वरः अकसवर्णे दीर्घः। 30 ई प्लस उ यु अति प्लस उच्चैः अत्युच्चैः अत्रापि इको यनचि। 31 ई प्लस उ यू गच्छति प्लस ऊर्ध्वम् गच्छत्यूर्ध्वम् अत्रापि इको यनचि। 32 ई प्लस ऋ युरु अति प्लस ऋणम् अत्युऋणम् इको यनचि। अस्य अपवादः अति स्पेस ऋणम् अत्रापि ऋत्यकः इति पाक्षिकः प्रकृतिभावः। 33 ई प्लस ल ऋ उपरि प्लस लकारः उपरि लकारः इको यनचि। 34 ई प्लस ये तर्हि प्लस एव तर्ह्येव इको यनचि। 35 ई प्लस ऐ यै मति प्लस ऐक्यम् मत्यैक्यम् इको यनचि। 36 ई प्लस ओ यो कति प्लस ओतवः कत्योतवः इको यनचि। 37 ई प्लस औ यौ अस्ति प्लस औरसः अस्त्यौरसः इको यनचि। 36 ई प्लस अ य गुणी प्लस असौ गुण्यसौ इको यनचि। अस्य अपवादत्रयम् प्रथमं गुणि प्लस असौ सूत्रम् इको सवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावस्य विकल्पेन भवतः। द्वितीय अपवादः गिरी प्लस अमु गिरी स्पेस अमु अत्र सूत्रम् ईदूते द्विवचनं प्रगृह्यम् इति प्रगृह्य संज्ञा सूत्रम् प्लुत प्रगृह्य अचिनित्यम् इति प्रकृतिभावः। तृतीय अपवादः अमी प्लस अत्र अमी स्पेस अत्र
अत्र अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 39 ई प्लस आ या धनी प्लस आदृतः धन्यादृतः अत्रापि इकोयनचि अस्य अपवादत्रयम् धनी स्पेस आदृतः अत्रापि इको सवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावस्य विकल्पेन भवतः द्वितीय अपवादः हरि प्लस आगतौ हरि स्पेस आगतौ अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः तृतीय अपवादः अमी प्लस आसते अमी स्पेस आसते अत्रापि अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः 40 ई प्लस ई गौरी प्लस इच्छति गौरीच्छति अकसवर्णे दीर्घः अस्य अपवादद्वयं प्रथम अपवादः अरि प्लस इतः अरि स्पेस इतः अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः द्वितीय अपवादः अमी प्लस इच्छन्ति अमी स्पेस इच्छन्ति अदसोमात् इति प्रगृह्य संज्ञा प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः 41 ई प्लस ई नारी प्लस ईश्वरः नारीश्वरः अकसवर्णे दीर्घः अस्यापि अपवादद्वयं गिरी प्लस ईशाते गिरी स्पेस ईशाते ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः द्वितीय अपवादः अमी प्लस ईश्वराः अमी स्पेस ईश्वराः अत्रापि अदसोमात् इति प्रगृह्य संज्ञा प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः 42 ई प्लस उ यु ऐरावती प्लस उन्मत्ता ऐरावत्युन्मता इकोयनचि अस्य अपवादत्रयं प्रथमं ऐरावती स्पेस उन्मता अत्रापि इको सवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावश्च विकल्पेन भवतः द्वितीय अपवादः गिरी प्लस उन्नतौ गिरी स्पेस उन्नतौ अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा प्लुत प्रगृह्याचिनित्यम् इति प्रकृति भावः तृतीय अपवादः अमी प्लस उद्धताः अमी स्पेस उद्धताः अदसोमात् इति प्रगृह्य संज्ञा प्लुत प्रगृह्याचिनित्यम् इति प्रकृति भावः 43 ई प्लस ऊ यू अवनी प्लस ऊषर अवन्यूषर इकोयनचि अस्य अपवादत्रयम् अवनी प्लस ऊषर तद्वदेव प्रकृतिभावः एव इको सवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावश्च विकल्पेन भवतः द्वितीय अपवादः शुचिनी प्लस ऊधसी प्रकृतिभावः तत्र ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः तृतीय अपवादः अमी प्लस ऊर्णायवः तद्वदेव अमी ऊर्णायवः अत्र अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः 44 ई प्लस ऋकारः इरु पराक्रमी प्लस ऋषभः पराक्रम्य ऋषभः इकोयनचि अस्य अपवादत्रयं प्रथमं पराक्रमी प्लस ऋषभः इको सवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावश्च विकल्पेन भवतः द्वितीय अपवादः मती प्लस ऋजु मती स्पेस ऋजु अत्र ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः तृतीय अपवादः अमी प्लस ऋषयः अमी ऋषयः तद्वदेव अत्र अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्याचिनित्यमिति प्रकृति भावः 45 ई प्लस ये गौरी प्लस येषा गौर्येषा इकोयनचि अस्य अपवादत्रयं गौरी स्पेस येषा
अत्रापि इको सवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावश्च विकल्पेन भवतः। द्वितीयापवादः गति प्लस एते गति स्पेस एते। अत्र ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः। तृतीयापवादः अमी प्लस एकादश अमी स्पेस एकादश। अत्र अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः। 46 ई प्लस ऐ यै वाणी प्लस ऐश्वरी वाण्यैश्वरी। अत्र इको यनचि अस्य अपवादत्रयं प्रथमं वाणी प्लस ऐश्वरी। अत्रापि इको सवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावस्य विकल्पेन भवतः। द्वितीयापवादः जगती प्लस ऐन्द्रे जगती स्पेस ऐन्द्रे। अत्र ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृतिभावः। तृतीयापवादः अमी प्लस ऐक्षुकाः अमी स्पेस ऐक्षुकाः तद्वदेव। अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृतिभावः। 47 ई प्लस ओ यो दरी प्लस ओकः दर्योकः इको यनचि अस्य अपवादत्रयं दरी प्लस ओकः इको असवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावश्च विकल्पेन भवतः। द्वितीयापवादः गुरुणी प्लस ओकसि गुरुणी स्पेस ओकसि तद्वदेव। ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः। तृतीय अपवादः अमी प्लस ओषाः तद्वदेव अमी स्पेस ओषाः। अत्र अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः। 48 ई प्लस औ यौ भवती प्लस औदध्यं भवत्यौद्धत्यम्। अत्र इको यनचि अस्य अपवादत्रयं भवति औद्धत्यम्। अत्रापि इको सवर्णे शाकल्यस्य ह्रस्वश्च इति ह्रस्वः प्रकृतिभावश्च विकल्पेन भवतः। द्वितीयापवादः मधुनी प्लस औषधे तद्वदेव मधुनी औषधे। अत्र ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः। तृतीयापवादः अमी प्लस औपाधिकाः तद्वदेव अमी औपाधिकाः। अत्रापि अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः। 49 उ प्लस अ व जातु प्लस असौ जात्वसौ इको यनचि। 50 उ प्लस आ वा सु प्लस आगतं स्वागतम् इको यनचि। 51 उ प्लस ई वि पचतु प्लस इति पचत्विति इको यनचि अस्य अपवाद चतुष्टयम्। प्रथमम् उ प्लस इति उ इति। अत्र निपात एकाञ्जना इति प्रगृह्य संज्ञा प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः। द्वितीयापवादः विति सूत्रम् उयः इति वकारः। तृतीयापवादः ऊ प्लस इति सूत्रम् ऊ। चतुर्थापवादः किमु प्लस उक्तं किं वुक्तं सूत्रं मयमुयो वो वा। 52 उ प्लस ई बी खलु प्लस ईदृशः खल वीदृशः इको यनचि। 53 उ प्लस ऊ स्वादु प्लस उदकं स्वादूदकम् अकसवर्णे दीर्घः अस्य अपवादः उ उमेशः। अत्रापि निपात एकाञ्जना इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः। 54 उ प्लस ऊ मृदु प्लस उदरः मृदूदरः अकसवर्णे दीर्घः। 55 उ प्लस ऋ बृ मधु प्लस ऋतुः मध्वृतुः इको यनचि अस्य अपवादः 711 ऋत्यकः इति पाक्षिकः प्रकृति भावः। 56 उ प्लस ए वे वदतु प्लस एवं वदत्वेवम्
इको एनर्जी 57 उ प्लस आई वै अणु प्लस ऐचत् अन्वैचत् इको एनर्जी 58 उ प्लस ओ मधु प्लस ओदनम मध्वोदनम इको एनर्जी 59 उ प्लस औ वौ पश्यतु प्लस औदार्यम पश्यत्वौदार्यम इको एनर्जी 60 उ प्लस अ व चमू प्लस अंशः चम वंशः इको एनर्जी अस्य अपवादद्वयम् प्रथम अपवादः धेनु प्लस अठतः तद्वदेव धेनु स्पेस अठतः 38 वर्त् ईदूदे द्विवचनं प्रगृह्यम् इति प्रगृह्य संज्ञा अनन्तरं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः द्वितीय अपवादः अमू प्लस असुरौ तद्वदेव अमू स्पेस असुरौ अत्रापि अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 61 उ प्लस आ वा उदाहरणं वधू प्लस आरामः वध्वारामः इको एनर्जी अत्रापि अपवादद्वयं प्रथमः गुरु प्लस आगतौ गुरु आगतौ तद्वदेव अत्रापि 38 वर्त् ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः द्वितीय अपवादः अमू प्लस आचार्यौ तद्वदेव अमू स्पेस आचार्यौ अत्रापि अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 62 उ प्लस ई वि खलपु प्लस इच्छा खलप विच्छा इको एनर्जी अत्रापि अपवादद्वयं प्रथमः तनु प्लस इह तनु स्पेस इह ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः द्वितीय अपवादः अमू प्लस इच्छतः तद्वदेव अमू स्पेस इच्छतः अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 63 उ प्लस ई बी कद्रू प्लस ईह कद्र्वीह इको एनर्जी अत्रापि अपवादद्वयं गुरु प्लस ईदृशौ तद्वदेव गुरु ईदृशौ ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः द्वितीय अपवादः अमू प्लस ईश्वर्यौ तद्वदेव अमू स्पेस ईश्वर्यौ अत्र अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 64 उ प्लस उ कमण्डलू प्लस उदरः कमण्डलूदरः अकसवर्णे दीर्घः अत्रापि अपवादद्वयं प्रथमः इषु प्लस उग्रौ इषु स्पेस उग्रौ अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः द्वितीय अपवादः अमू प्लस उत्पले तद्वदेव अमू स्पेस उत्पले अत्रापि अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 65 उ प्लस ऊ श्वश्रू प्लस ऊहः श्वश्रूहः अकसवर्णे दीर्घः अपवादद्वयं प्रथमः चारू प्लस ऊरू चारू स्पेस ऊरू ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः द्वितीय अपवादः अमू प्लस ऊर्मि अमू स्पेस ऊर्मि अत्रापि अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 66 उ प्लस ऋ वृ आत्मभू प्लस ऋक् आत्मवृक् इको एनर्जी अत्र अपवादत्रयं प्रथमम् आत्मभू प्लस ऋक् अत्र ऋत्यकः इति पाक्षिक प्रकृति भावः द्वितीय अपवादः भानु प्लस ऋजू भानु स्पेस
ऋजु ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञासूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः तृतीय अपवादः अमू प्लस ऋत्विजौ अमू स्पेस ऋत्विजौ अत्र अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 67 ऊ प्लस ए वे स्वभू प्लस येषण स्वभ्वेषण इको एनचि अपवादद्वयं प्रथमः वटू प्लस एधेते वटू स्पेस एधेते अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः द्वितीय अपवादः अमू प्लस एधसी अमू स्पेस एधसी अत्रापि अधसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 68 ऊ प्लस आई वै वधू प्लस ऐकपत्यं वध्वैकपत्यम् इको एनचि अपवादद्वयं प्रथमः पटू प्लस ऐश्वरौ तद्वदेव पटू स्पेस ऐश्वरौ ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः द्वितीयापवादः अमू प्लस ऐहिकौ अमू स्पेस ऐहिकौ अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 69 ऊ प्लस ओ वो वामोरू प्लस ओष्ठः वाम्वोरोष्ठः इको एनचि अपवादद्वयं प्रथमं कटू प्लस औषधी तद्वदेव कटू स्पेस औषधी ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः द्वितीय अपवादः अमू प्लस ओघौ तद्वदेव अमू स्पेस ओघौ अत्रापि अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 70 ऊ प्लस औ वौ चमू प्लस औपम्यं चम वौपम्यम् इको एनचि अपवादद्वयं प्रथमः पंगू प्लस औदनिकौ तद्वदेव पंगू स्पेस औदनिकौ अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः द्वितीयापवादः अमू प्लस औरसौ तद्वदेव अमू औरसौ अदसोमात् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 71 ऋ प्लस अ र गंतृ प्लस अनः गंत्रणः इको एनचि 72 ऋ प्लस आ रा धातृ प्लस आज्ञा धात्राज्ञा इको एनचि 73 ऋ प्लस ई रि वक्तृ प्लस इच्छा वक्तृच्छा इको एनचि 74 ऋ प्लस ई री मातृ प्लस ईप्सा मातृप्सा इको एनचि 75 ऋ प्लस उ रु दातृ प्लस उत्तमं दातृत्तमं इको एनचि 76 ऋ प्लस ऊ रू पठितृ प्लस ऊहः पठितृहः इको एनचि 77 ऋ प्लस ऋ मातृ प्लस ऋणं मातॄणम् अकसवर्णे दीर्घः अस्य अपवादद्वयं मातृणं वारति सवर्णे ऋव इति वार्तिकम् द्वितीयापवादः मातृ स्पेस ऋणं ऋत्यकः इति पाक्षिकः प्रकृतिभावः 78 ऋ प्लस ए रे पोतृ प्लस एधः पोत्रेधः इको एनचि 79 ऋ प्लस आई रै धातृ प्लस ऐश्वर्यं धात्रैश्वर्यम् इको एनचि 80 ऋ प्लस ओ रो होतृ प्लस ओदनः होत्रोदनः इको एनचि 81 ऋ प्लस औ रौ स्वसृ प्लस औद्धत्यं स्वस्रौद्धत्यम् इको एनचि 82 ए प्लस अ आई
अग्नि प्लस जस् अस् सूत्रं जसि च इति गुणः। अग्ने प्लस अस् सूत्रं एचो यवा यावः सकारस्य ऋत्व विसर्गौ अग्नयः। अस्य अपवादद्वयं। प्रथमः गृहे प्लस अस्मि गृहे अस्मि सूत्रम् एङ्गपदान्तात् अति। द्वितीय अपवादः रमे प्लस अमु रमे स्पेस अमू। अत्रापि ईदूदे द्विवचनं प्रगृह्यम् इति प्रगृह्य संज्ञा अनन्तरं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः। 83 ए प्लस आ अया रामे प्लस आस्था रामयास्था सूत्रम् एचो यवा यावः। अस्य अपवादद्वयं। प्रथमः राम स्पेस आस्था सूत्रं लोपः शाकल्यस्य इति यलोपः। अनन्तरं पूर्वत्रासिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति। द्वितीयापवादः फले प्लस आसाते अत्र फले आसाते। अत्र ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः। 84 ए प्लस ई अयि रवे प्लस इह रव इह अत्र एचो यवा यावः। अस्य अपवादः रव प्लस इह सूत्रं लोपः शाकल्यस्य इति यलोपः। द्वितीय अपवादः मित्रे प्लस इच्छतः मित्रे स्पेस इच्छतः। अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः। 85 ए प्लस ई अयि एधते प्लस ईशः एदत्तईशः अत्रापि एचो यवा यावः। अस्य अपवादद्वयं। प्रथमः एधत ईशः अत्र लोपः शाकल्यस्य इति यलोपः पूर्वत्रासिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति। द्वितीय अपवादः वर्धेते प्लस ईश्वरौ वर्धेते स्पेस ईश्वरौ अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः। 86 ए प्लस उ अयु हरे प्लस उत्तिष्ठ हरयुत्तिष्ठ अत्रापि एचो यवा यावः। अत्र अपवादद्वयं। प्रथमः हर प्लस उत्तिष्ठ अत्रापि लोपः शाकल्यस्य इति यलोपः अनन्तरं पूर्वत्रासिद्धम् इति लोपस्य असिद्धत्वात् सन्धिकार्यं न भवति। द्वितीय अपवादः एते प्लस उत्तरे तद्वदेव एते उत्तरे अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः। 87 ए प्लस उ अयु ते प्लस ऊचुः तयूचुः अत्रापि एचो अयवा यावः। अस्य अपवादद्वयं। त प्लस ऊचुः अत्रापि लोपः शाकल्यस्य इति लोपः पूर्वत्र असिद्धम् इति लोपस्य असिद्धत्वात् सन्धिकार्यं न भवति। द्वितीय अपवादः एते प्लस ऊचतुः एते ऊचतुः तद्वदेव अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः। 88 ए प्लस ऋ ऐर् एते प्लस ऋतवः एते ऋतवः अत्र एचो यवा यावः। अस्य अपवादद्वयं। प्रथमः एत ऋतवः अत्र लोपशाकल्यस्य इति यलोपः पूर्वत्रासिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति। द्वितीय अपवादः बाले प्लस ऋच्छतः तदेव तिष्ठति बाले स्पेस ऋच्छतः
ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञासूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 89 ए प्लस ए अये हरये प्लस एतत् हरय एतत् यचो अयवायावः अपवादद्वयं प्रथमः हरय प्लस एतत् अत्र लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति द्वितीय अपवादः लते प्लस एधेते तदेव तिष्ठति लते स्पेस एधेते अत्र ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः अनन्तरं 90 ए प्लस ऐ अयै सर्वे प्लस ऐश्वर्यं सर्वयैश्वर्यम् अत्र एचो अयवायावः अस्य अपवादद्वयं सर्व ऐश्वर्यं तथैव तिष्ठति अत्र लोपशाकल्यस्य इति यलोपः अनन्तरं पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति द्वितीय अपवादः ते प्लस ऐतिह्ये तथैव तिष्ठति ते स्पेस ऐतिह्ये अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञासूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 91 ए प्लस ओ अयो ते प्लस ओकः तयोकः एचो अयवायावः अपवादद्वयं प्रथमः त ओकः लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति द्वितीय अपवादः एते प्लस ओदने एते ओदने अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञासूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 92 ए प्लस औ अयौ आसते प्लस औरसाः आसतयौरसाः एचो अयवायावः अपवादद्वयं प्रथमः आसत औरसाः लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति द्वितीय अपवादः के प्लस औषधे तथैव तिष्ठति के स्पेस औषधे अत्रापि ईदूदे द्विवचनं प्रगृह्यमिति प्रगृह्य संज्ञासूत्रं प्लुत प्रगृह्य अचिनित्यमिति प्रकृति भावः 93 ऐ प्लस अ आय रमायै प्लस अर्प्यते रमायायर्प्यते एचो अयवायावः अस्य अपवादः रमाया अर्प्यते अत्रापि लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धम् इति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति 94 ऐ प्लस आ आया गौर्यै प्लस आसनं गौर्यायासनम् यचो अयवायावः अस्य अपवादः गौर्या आसनम् अत्रापि लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धम् इति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति 95 ऐ प्लस इ आयि तस्मै प्लस इदं तस्माइदं एचो अयवायावः अस्य अपवादः तस्मा स्पेस इदम् अत्रापि लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति 96 ऐ प्लस इ आयि तस्यै प्लस ईहते तस्याईहते एचो अयवायावः अस्य अपवादः तस्या स्पेस ईहते अत्रापि लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति 97 ऐ प्लस उ आयु श्रियै प्लस उद्यतः श्रियायुद्यतः यचो अयवायावः अस्य अपवादः श्रिया स्पेस उद्यतः लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धम् इति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति 98 ऐ प्लस उ आयु वध्वै प्लस ऊधस्यं पद्वायुधस्यम्
यचो अयवा यावः अस्य अपवादः वध्वा स्पेस ऊधस्यम् लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धम् इति यलोपस्य असिद्धत्वात् सन्धिकार्यं न भवति 99 आई प्लस ऋ आयृ उमायै प्लस ऋषभः उमायायृषभः यचो अयवा यावः अस्य अपवादः उमाया स्पेस ऋषभः लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् न सन्धिकार्यम् 100 आई प्लस ए आये गोप्यै प्लस येषः गोप्यायेषः यचो अयवा यावः अस्य अपवादः गोप्या स्पेस येषः लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् न सन्धिकार्यम् 101 आई प्लस आई आयै एधै प्लस ऐश्वर्येण एधायैश्वर्येण यचो अयवा यावः अस्य अपवादः एधा स्पेस ऐश्वर्येण लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धम् इति यलोपस्य असिद्धत्वात् न सन्धिकार्यम् 102 आई प्लस ओ आयो मत्यै प्लस ओषधिः मत्यायोषधिः यचो अयवा यावः अस्य अपवादः मत्या स्पेस ओषधिः लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् न सन्धिकार्यम् 103 आई प्लस औ आयौ नद्यै प्लस औन्नत्यम् नद्यायौन्नत्यम् यचो अयवा यावः अपवादः नद्या स्पेस औन्नत्यम् लोपशाकल्यस्य इति यलोपः पूर्वत्र सिद्धमिति यलोपस्य असिद्धत्वात् न सन्धिकार्यम् 104 ओ प्लस अ अव विष्णु शश अस् सूत्रं जसि च इति गुणः विष्णु प्लस अस् विष्णवः एचो अयवा यावः अस्य पञ्चपवादाः प्रथमः विधो प्लस अव विधोव अत्रापि 82 वत् एङ्ग पदान्तात् अति इति विधोव द्वितीयापवादः गो प्लस अग्रम गो स्पेस अग्रम सूत्रं सर्वत्र विभाषा गो इति वा प्रकृति भावः तृतीयः गोग्रम अत्रापि एङ्ग पदान्तात् अति चतुर्थापवादः गवाग्रम सूत्रम् अवङ् स्फोटायनस्य पञ्चमापवादः अहो प्लस अयम् अहो स्पेस अयम् सूत्रम् ओत् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 105 ओ प्लस आ अवा शंभो प्लस आगच्छ शंभवागच्छ यचो अयवा यावः अत्र अपवादत्रयम् प्रथमः शंभ प्लस आगच्छ लोपशाकल्यस्य इति वलोपः वलोपस्य असिद्धत्वात् पूर्वत्र सिद्धम् इति न सन्धिकार्यम् द्वितीय अपवादः गो प्लस आकृतिः गवाकृतिः अवङ् स्फोटायनस्य तृतीय अपवादः नो प्लस आस्ते नो स्पेस आस्ते अत्रापि ओत् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 105 ओ प्लस ई अवि प्रभो प्लस इह प्रभविह एचो अयवा यावः अपवाद चतुष्टयम् प्रथमः प्रभ प्लस इह लोपशाकल्यस्य इति वलोपः पूर्वत्र सिद्धम् इति वलोपस्य असिद्धत्वात् न सन्धिकार्यम् द्वितीय अपवादः गो प्लस इन्द्रः गवेन्द्रः सूत्रम् इन्द्रे च तृतीय अपवादः अथो प्लस इच्छति अथो स्पेस इच्छति अत्रापि ओत् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः चतुर्थ अपवादः प्रभो प्लस इति तथैव तिष्ठति प्रभो इति सूत्रं संबुद्धौ शाकल्यस्येतावनार्षे इति वा प्रगृह्य संज्ञा 107 ओ प्लस ई अवी मधो प्लस ईशः मध्वीशः
एचो एवा यावः अपवादत्रयं प्रथमः मध प्लस ईशः लोपशाकल्यस्य इति वलोपः पूर्वत्र सिद्धमिति वलोपस्य असिद्धत्वात् न सन्धि कार्यम् तृतीय अपवादः गो प्लस ईश्वरः गवेश्वरः अत्र अवङ् स्फोटायनस्य तृतीय अपवादः आहो प्लस ईशते अत्र ओत् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 108 ओ प्लस उ अवु गुरो प्लस उत्तिष्ठ गुर्वुत्तिष्ठ एचो एवा यावः अपवादत्रयं गुर प्लस उत्तिष्ठ गुर उत्तिष्ठ लोपशाकल्यस्य अनन्तरं पूर्वत्र सिद्धम् द्वितीय अपवादः गो प्लस उद्धः गवोद्धः अवङ् स्फोटायनस्य तृतीय अपवादः उताहो प्लस उत्सवः उताहो स्पेस उत्सवः अत्र ओत् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 109 ओ प्लस उ अवू द्यो प्लस ऊर्मिः द्यवूर्मिः एचो एवा यावः अपवादत्रयं प्रथमः द्य ऊर्मिः अत्रापि लोपशाकल्यस्य इति वलोपः पूर्वत्र सिद्धम् इति लोपस्य असिद्धत्वात् न सन्धि कार्यम् द्वितीय अपवादः गो प्लस ऊहः गवोहः अवङ् स्फोटायनस्य तृतीय अपवादः अथो प्लस ऊचुः अथो स्पेस ऊचुः तथैव अत्रापि ओत् इति प्रगृह्य संज्ञा सूत्रं प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 101 ओ प्लस ऋ अवृ तरो प्लस ऋध्यसि तरवृध्यसि एचो एवा यावः अपवादद्वयं प्रथमः तर प्लस ऋध्यसि लोपशाकल्यस्य इति लोपः पूर्वत्र सिद्धम् इति लोपस्य असिद्धत्वात् न सन्धि कार्यम् द्वितीय अपवादः अहो प्लस ऋषयः तथैव तिष्ठति अहो ऋषयः ओत् इति प्रगृह्य संज्ञा प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 111 ओ प्लस ए अवे तणो प्लस एवं तन्वेवम् अत्रापि एचो एवा यावः अपवादद्वयं प्रथमः तन प्लस एवं लोपशाकल्यस्य इति लोपः पूर्वत्र सिद्धम् इति असिद्धत्वात् न सन्धि कार्यम् द्वितीय अपवादः आहो प्लस एते तथैव तिष्ठति आहो एते ओत् इति प्रगृह्य संज्ञा प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 112 ओ प्लस ऐ अवै वटो प्लस ऐक्यं वटवैक्यम् एचो एवा यावः अत्रापि अपवादद्वयं वट प्लस ऐक्यं लोपशाकल्यस्य पूर्वत्र सिद्धम् द्वितीय अपवादः नो प्लस ऐरेयं तथैव तिष्ठति नो प्लस ऐरेयम् ओत् इति प्रगृह्य संज्ञा प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 113 ओ प्लस ओ अवो क्रतो प्लस ओजस्विन् क्रतवोजस्विन् एचो एवा यावः अत्रापि अपवादद्वयं क्रत स्पेस ओजस्विन् लोपशाकल्यस्य पूर्वत्र सिद्धम् द्वितीय अपवादः अहो प्लस ओघः तथैव तिष्ठति अहो स्पेस ओघः ओत् इति प्रगृह्य संज्ञा प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 114 ओ प्लस औ अवौ इषो प्लस औजस्यम् इषवौजस्यम् एचो एवा यावः अपवादद्वयं प्रथमः ईश औजस्यम् लोपशाकल्यस्य पूर्वत्र सिद्धम् द्वितीय अपवादः अथो प्लस औचित्ति तथैव तिष्ठति अथो स्पेस औचित्ति ओत् इति प्रगृह्य संज्ञा प्लुत प्रगृह्य अचिनित्यम् इति प्रकृति भावः 115 औ प्लस अ आव बालौ प्लस अटतः बालावटतः एचो एवा यावः अत्रापि अपवादः बाला अटतः लोपशाकल्यस्य अनन्तरं पूर्वत्र सिद्धम् 116
औ प्लस आ आव करौ प्लस आयतौ करावायतौ एचो अयवा यावः अस्य अपवादः करा स्पेस आयतौ लोपशाकल्यस्य पूर्वत्र सिद्धम् 117 औ प्लस ई आवि वृक्षौ प्लस इह वृक्षाविह एचो अयवा यावः अस्य अपवादः वृक्षा स्पेस इह लोपशाकल्यस्य पूर्वत्र सिद्धम् 118 औ प्लस ई आवि तौ प्लस ईश्वरौ तावीश्वरौ एचो अयवा यावः अपवादः ता स्पेस ईश्वरौ लोपशाकल्यस्य पूर्वत्र सिद्धम् 119 औ प्लस उ आऊ एतौ प्लस उन्नतौ एता उन्नतौ एचो अयवा यावः अस्य अपवादः एता स्पेस उन्नतौ लोपशाकल्यस्य पूर्वत्र सिद्धम् 120 औ प्लस उ आऊ रवौ प्लस ऊर्जा रवा ऊर्जा एचो अयवा यावः अपवादः रवा स्पेस ऊर्जा लोपशाकल्यस्य पूर्वत्र सिद्धम् 121 औ प्लस ऋ आवृ शुचौ प्लस ऋषिः शुचा वृषिः एचो अयवा यावः अपवादः शुचा स्पेस ऋषिः लोपशाकल्यस्य 122 औ प्लस ए आवे वत्सौ प्लस एधेते वत्सा वेधेते एचो अयवा यावः अपवादः वत्सा स्पेस एधेते लोपशाकल्यस्य 123 औ प्लस ऐ आवै मतौ प्लस ऐक्यं मता वैक्यं एचो अयवा यावः अपवादः मता स्पेस ऐक्यं लोपशाकल्यस्य 124 औ प्लस ओ आवो अग्नौ प्लस ओषः अग्नावोषः एचो अयवा यावः अपवादः अग्ना स्पेस ओषः लोपशाकल्यस्य 125 औ प्लस औ आवौ मधौ प्लस औत्सुक्यं मधावौत्सुक्यं एचो अयवा यावः अपवादः मधा स्पेस औत्सुक्यं लोपशाकल्यस्य श